श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो 4 क्रिएशन ऑफ द फोर्थ ऑर्डर चैप्टर 1 जियोलॉजिकल टेबल ऑफ द डॉटर्स ऑफ मनु। मैत्रेय उवाच मनोस्तुषतरूपायां तिस्रकन्याश्च जज्ञिरे आकूतिर्देवहूतिश्च प्रसूतिर् इति विश्रुताः आकूतिं रुचये प्रादाद् अपि भ्रातृमतिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिः स भगवान् रुचिस्तस्याम् अजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समादिना यस्तयो पुरुषः साक्षाद् विष्णुर्यज्ञस्वरूपदृक् या स्त्री सा दक्षिणा भूतेर्अंशभूतानपायिनी आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणाम् ताम कामयानाम भगवान् उवाह यजुषां पतिः तुष्टायां तोषमापन्नो जनयद्वादशात्मजान् तोषप्रतोषसन्तोषो भद्रशान्तिरिडस्पतिः यिद्मकविर्विभुस्वह्नः सुदेवो रोचनो द्विषट् तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयो यज्ञसुरगणेश्वरः प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्तॄणाम् अनुवृत्तं तदन्तरम् देवहूतिम् अदात्तात् खड्गमायात्मजां मनुः तत्सम्बन्धिश्रुतप्रायं भवता गततो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गः त्रिलोक्यां विततो महान् या कर्दमसुता प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे पत्नी मरीचेस्तु कला सुषुवे कर्दमात्मजा कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमा सूतविरजं विश्वगं च परन्तप देवकुल्यां हरे पाद शौचाद्याभूत्सरिद्दिवः अत्रेपत्यनसूयात्रीन् जज्ञेषु यशसस्सुतान् दत्तं दुर्वाससं सोमम् आत्मेष ब्रह्म सम्भवान् विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठाः
स्थित्युत्पद्यन्तहेतवः किञ्चिच्चिकीर्षवो जाता एतद् आज्ञाहि मे गुरो। मैत्रेय उवाच ब्रह्मणा चोदितसृष्टा अत्रिर्ब्रह्मविधां वरः सह पत्न्यायया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तभक पलाशाशोककानने वार्भिस्रवद्भिरुद्घुष्टे निर्विन्द्यायासमन्ततः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठत्येकपादेन निर्द्वन्द्वो निलभोजनः शरणं तं प्रपद्येऽहं ययेव जगदीश्वरः प्रजाम् आत्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैतसाग्निना निर्गतेन मुनिर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्व सिद्धविद्यादरोरगैः वितायमानयशसस्तदाश्रमपदं ययुः तत्प्रादुर्भावसंयोग विद्योदितमना मुनिः उत्तिष्ठन् एकपादेन ददर्श विबुदर्शवान् प्रणम्य दण्डवद्भूमा उपतस्तेऽर्हणाञ्जलिः वृषहंसः सुपर्णस्तान् स्वैष्वैश्चिह्नैश्च चिह्नितान् कृपावलोकेन ह सद् वदनेनोपलम्बितान् तद्रोचिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जन् अस्तावीत् संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिर् उवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्म विष्णुगिरिशा प्रणतोऽस्म्यहं वस्तेभ्यः क एव भवतां म इहोपहूतः एको मयेह भगवान् विविधप्रधानैः चित्तीकृतप्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि धूराद् भ्रूतप्रसीदत महान् इह विस्मयो मे। मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुदर्शवाः प्रत्याहूश्लक्ष्णया वाचा प्रहस्यतं ऋषिं प्रभो देवा ऊचुः यता कृतस्ते सङ्कल्पो भाव्यं ते नैव नान्यता सत्सङ्कल्पस्य ते ब्रह्मन् यद्वैद्यायति ते वयम् अतास्मदंशभूतास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रं ते विस्रप्स्यन्ती च ते यशः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयो सम्यग् दम्पत्योर्मिषतोस्ततः सोमो भूद्ब्रह्मणोऽंशेन
धत्तो विष्णोस्तु योगविते धुर्वासा शंकरस्यांशो निबोधांगिरस प्रजाः श्रद्धात्वंगिरस पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तता तत्पुत्रावपरावास्ताम् ख्यातौ स्वारोचिषेन्तरे उत्तत्यो भगवान् साक्षाद् ब्रह्मिष्टश्च बृहस्पतिः पुलस्त्यो जनयत्पत्न्याम् अगस्त्यं च हविर्भुवि सोऽन्यज्जन्मनिदह्राग्निर् विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुतः रावणकुम्भकर्णश्च ततान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रीन् असूतसतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या बालकिल्यान् असूयत ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्म तेजसा ऊर्जायां जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रदानास्ते सप्त ब्रह्मर्षयो मलाः चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बणो वसुभृद्यानो युमान् शक्त्यादयो परे चित्तिस्त्वतर्वणपत्नी लेभे पुत्रं द्रुतव्रतं धद्यञ्चम् अश्वशिरसं भृगोर्वंशं निबोध मे भृगुख्यात्यां महाभागः पत्न्यां पुत्रान् अजीजनत् दातारं च विदातारं श्रियं च भगवत्पराम् आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां तयोरभवतां मृखण्डप्राणयेव च मार्खण्डेयो मृखण्डस्य प्राणाद्वेदशिरामुनिः खविश्च भार्गवो यस्य भगवान् उशनासुतः तयेते मुनयक्षत्तर्लोकान् सर्गैरभावयन् एष कर्दमदौहित्र सन्तानकथितस्तव शृण्वत श्रद्धदानस्य सद्यपापहरपरः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः तस्यां ससर्ज दुहितृः षोडशामललोचनाः त्रयोदशादाद्धर्माय ततैकाम् अग्नये विभुः पितृव्ययेकां युक्तेभ्यो भवायैकां भवच्चिदे श्रद्धा मैत्री दया शान्ते तुष्टिपुष्टिक्रियोन्नतिः बुद्धिर्मेधातिक्षाह्रीर्मूर्तिर्धर्मस्य पत्न्यः श्रद्धासूतशुभं मैत्री प्रसादम् अभयं दया शान्तिसुखं मुदं तुष्टिः स्मयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षातु
क्षेमं ह्रीप्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर् नरनारायणावृषि ययोर्जन्मन्यदो विश्वम् अभ्यनन्दत् सुनिर्वृतम् मनांसि ककुभो वाताः प्रसेदु सरितोद्रयः दिव्यवाद्यन्ततूर्याणि पेतुकुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपतस्तुरभीष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदं खेरूपभेदम् इव तत्प्रतिचक्षणाय येतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यधिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणान् अनुमेय तत्त्वः दृश्याद्अदभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकैर्ययतुर् अर्चितौ गन्धमादनम् ताव इमौ वै भगवतो हरेरंशा विहागतौ बारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्नेरात्मजां स्त्रीन् अजीजनत् पावकं पवमानं च शुचिं च हुतभोजनम् हेभ्योऽग्नयः समभवन् चत्वारिंशच्च पञ्च च त एवैको न पञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन् नामभिर्ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तु ते अग्निष्वात्ता बर्हिषदः सौम्यापितर आज्यपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वदा तेभ्यो दधार कन्ये द्वे वयुनां दारिणीं स्वदा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवम् अनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्यप्रतिरूपे स्वे भवायानागसे रुषा अप्रौढैवात्मनात्मानम् अजहाद्योगसंयुता हरि ॐ तत्सत्।